Thank you.
ॐ श्री गुरुभ्यो नमः हरिः ॐ ॐ जातवेदसे सुनवामसो मम राति यतो निदहाति वेदः स नः पर्गदति दुर्गाणि विश्वानावे सिन्धन्दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफले कुजुष्टा दुर्गां देवे गुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पोश्च पृच्छे बहुला न उर्वे भवातोक तनयाय संयोः विश्वानि नो दुर्गः जातवेदस्यन्धन्नना दुरिताते पर्षे अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवित् तनो ना पृतनाजितगुं सहमानमुग्रमग्निगुं भुवे परमाच्छदस्तात् स नः पर्गदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरिताग्निः प्रत्नोषि कमेड्यो अध्वरेषु सनाच्च होता नव्यश्च सत्से स्वाञ्चाग्ने तनुवं विप्रयस्वास्मभ्यञ्जसो भगमायजस्व गोभिर्जुष्टमयजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसा नो वैष्णवी लोक इह मादयन्ता कात्यायनाय विद्महे कन्यकुमारि धीमहि तं नो दुर्गिः प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो तां महाबह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवेमुपह्वये देवेर्जुहतां कां सोऽस्मितां हिरण्यप्राकारमार्द्राञ्जलन्ते तृप्तां तर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ते श्रियल्लो देवदुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये अलक्ष्मीर्भे नश्यत त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलाञ्ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणी
ईश्वरे गुम सर्वभूतानां तामिहो पह्वये मनसः काममाकोतिं वातः सत्यमशीमहे पशूनां रूपमन्नस्य मयिष्टेष्टयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपस्रजन्तस्तिग्धानि चिक्लेतवस मे गृहे निच देवे मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सोऽद्यां हिरण्मयीं लक्ष्मीञ्जातवेदोमावह आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीञ्जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभोतङ्गावो दास्यश्वामिन्देयं पुरुषानहम् महादेव्येत विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मेः प्रचोदयात् श्रीर्वर्चस्वमायुष्यमारोग्यमाविदाच्छोभमहीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः हरिः ॐ।
Thank you.